ನಮಸ್ತೆ ವೀಕ್ಷಕರೇ ಇವತ್ತು ಶುಕ್ರವಾರ ಶ್ರೀಲಕ್ಷ್ಮಿ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರವನ್ನು ತಮ್ಮ ಮುಂದೆ ಪ್ರಸ್ತುತಪಡಿಸುತ್ತಿದ್ದೇನೆ ನೋಡಿ ಕೇಳಿ ಆಶೀರ್ವದಿಸಿ स्त्रीगणे इंशान महा देवयावचा देव देव महा देवात्र कालज्ञमेश्वरा करुणा कर देवेशाभक्तानुग्रहकारका अष्टोतरशतमलक्ष्मियां श्रोतुमिच्छा मिदतपता देविसाधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदा श्रवणात् भुक्तिमुक्तिदं राजवश्यकरं देव्यं गुह्यात् गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां मिशीनां नित्यदायकम्

वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मिनी पद्मनिभि निधिर्भियुक्तां सदा शक्तिभिः सरसि सरसिजनिले सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे करिप्रसीद त्रिभुवन हरि ॐ प्रकृतिं विकृतं विद्यां सर्वभूतैतप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयं पद्मां शुचिं स्वाहं स्वधा सुधाम् धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अतिथिञ्चतिथिं दीप्तां सुधां सुधारिणीं नमामि कमलाकान्तां कामाक्षी क्षीरसम्भवाम् अनुग्रहपदां बुद्धिमनखां हरिवल्लभां अशोकामृतां दीप्तां लोकविशोकविनाशिनीं नमामि धर्मनिलयां करुणालोकदेवताम् नमामि धर्मनिलयां करुणालोकवेदमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रं रमां पद्ममालाधरं देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसदाभिमुखं प्रभा नमामि चन्द्रवदनां चन्द्रा चन्द्रसहोदरीम् चतुर्भुधां भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजनिं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्ब्रश भास्करीं बिल्वनिलयाम्रारोहां यशस्विनीं वसुन्धरामादाराङ्गं हरणिं हेममाल्यं

नवदुर्गामहाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां मुन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी वि श्रीविष्णुहृत्कमलवासि विश्वमातः क्षीरोदये कमलगोमर्भगौरी गौ लक्ष्मीप्रसीद सततं नो जपे षण्मासं दारिद्र्यद्वोसनं कृत्वा सर्वमाप्नोति यत्ततः देविनामसहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियामाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पटेरमात्रकम् अष्टैश्वर्यमाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नामस्तोत्र मम्बा परं शतं भक्त्वा तु विपुलान् भोगा न स्या साविज्ञमाप्नुयात् येन श्रियममाप्नोति कोटिजन्म प्रातःकाले पटे नित्यं सर्वदुःखोपशान्ते पटं सुचिन्तये देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम्